श्री अङ्गारक अष्टोत्तरशतनामावलिः। ॐ महीसुताय नमः। ॐ महाभागाय नमः। ॐ मङ्गलाय नमः। ॐ मङ्गलप्रदाय नमः। ॐ महावीराय नमः। ॐ महाशूराय नमः। ॐ महाबलपराक्रमाय नमः। ॐ महारौद्राय नमः। ॐ महाभद्राय नमः। ॐ माननीयाय नमः। ॐ दयाकराय नमः। ॐ मानदाय नमः। ॐ अपर्वणाय नमः। ॐ क्रूराय नमः। ॐ तापपापविवर्जिताय नमः। ॐ सुप्रतीपाय नमः। ॐ सुताम्राक्षाय नमः। ॐ सुब्रह्मण्याय नमः। ॐ सुखप्रदाय नमः। ॐ वक्रस्तम्भादिगमनाय नमः। ॐ वरेण्याय नमः। ॐ वरदाय नमः। ॐ सुखिने नमः। ॐ वीरभद्राय नमः। ॐ विरूपाक्षाय नमः। ॐ विदूरस्थाय नमः। ॐ विभावसे नमः। ॐ नक्षत्रचक्रसञ्चारिणे नमः। ॐ क्षत्रपाय नमः। ॐ क्षात्रवर्जिताय नमः। ॐ क्षयवृद्धिविनिर्मुक्ताय नमः। ॐ क्षमायुक्ताय नमः। ॐ विचक्षणाय नमः। ॐ अक्षीणफलदाय नमः। ॐ चतुर्गोचराय नमः। ॐ वीतरागाय नमः। ॐ वीतभयाय नमः। ॐ विज्वराय नमः। ॐ विश्वकारणाय नमः। ॐ नक्षत्रराशिसञ्चाराय नमः। ॐ नानाभयनिकृन्तनाय नमः। ॐ कमनीयाय नमः। ॐ दयासाराय नमः। ॐ कनत्कनकभूषणाय नमः। ॐ भयघ्नाय नमः। ॐ भव्यफलदाय नमः। ॐ भक्ताभयवरप्रदाय नमः। ॐ शत्रुहन्त्रे नमः। ॐ समुपेताय नमः। ॐ शरणागतपोषकाय नमः। ॐ साहसाय नमः। ॐ सद्गुणाध्यक्षाय नमः। ॐ साधवे नमः। ॐ समरदुर्जयाय नमः। ॐ दुष्टदूराय नमः। ॐ शिष्टपूज्याय नमः। ॐ सर्वकष्टनिवारकाय नमः। ॐ दुश्चेष्टवारकाय नमः। ॐ दुःखभञ्जनाय नमः। ॐ दुर्धराय नमः। ॐ हरये नमः। ॐ दुःखस्वप्नहन्त्रे नमः। ॐ दुर्धर्षाय नमः। ॐ दुष्टगर्वविमोचकाय नमः। ॐ भरद्वाजकुलोद्भूताय नमः। ॐ भूसुताय नमः। ॐ भव्यभूषणाय नमः। ॐ रक्ताम्बराय नमः। ॐ रक्तवपुषे नमः। ॐ भक्तपालनतत्पराय नमः। ॐ चतुर्भुजाय नमः। ॐ गदाधारिणे नमः। ॐ मेषवाहनाय नमः। ॐ अमिताशनाय नमः। ॐ मिताशनाय नमः। ॐ शक्तिशूलधराय नमः। ॐ शक्ताय नमः। ॐ शस्त्रविद्याविशारदाय नमः। ॐ तार्किकाय नमः। ॐ तापसाधाराय नमः। ॐ तपस्विने नमः। ॐ ताम्रलोचनाय नमः। ॐ तप्तकाञ्चनसङ्काशाय नमः। ॐ रक्तकिञ्जल्कसन्निभाय नमः। ॐ गोत्राधिदेवताय नमः। ॐ गोमध्यचराय नमः। ॐ गुणविभूषणाय नमः। ॐ असृजे नमः। ॐ अङ्गारकाय नमः। ॐ वक्त्रे नमः। ॐ देवाधीशाय नमः। ॐ जनार्दनाय नमः। ॐ सूर्ययाम्यप्रदेशस्थाय नमः। ॐ यौवनाय नमः। ॐ याम्यदिङ्मुखाय नमः। ॐ त्रिकोणमण्डलगताय नमः। ॐ त्रिदशाधिपसन्नुताय नमः। ॐ शुचये नमः। ॐ शुचिकराय नमः। ॐ शूराय नमः। ॐ शुचिवश्याय नमः। ॐ शुभावहाय नमः। ॐ मेषवृश्चिकराशीशाय नमः। ॐ मेधाविने नमः। ॐ मितभाषिणे नमः। ॐ सुखप्रदाय नमः। ॐ सुरूपाक्षाय नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। ॐ श्रीमते अङ्गारकाय नमः। इति अङ्गारक अष्टोत्तरशतनामावलिः सम्पूर्णम्। अङ्गारकाष्टोत्तरशतनामस्तोत्रम्। महीसुतो महाभागः मङ्गलो मङ्गलप्रदः महावीरो महाशूरः महाबलपराक्रमः महारौद्रो महाभद्रमाननीयो दयाकरः मानदो पर्वणः क्रूरः तापपापविवर्जितः सुप्रतीपः सुताम्राक्षः सुब्रह्मण्यो सुखप्रदः वक्रस्तम्भादिगमनः वरेण्यो वरदः सुखी वीरभद्रो विरूपाक्षः विदूरस्थो विभावसुः नक्षत्रचक्रसञ्चारी क्षत्रपो क्षात्रवर्जितः क्षयवृद्धिविनिर्मुक्तः क्षमायुक्तो विचक्षणः अक्षीणफलदश्चैव चतुर्गोचर एव च वीतरागो वीतभयः विज्वरो विश्वकारणः नक्षत्रराशिसञ्चारः नानाभयनिकृन्तनः कमनीयो दयासारः कनत्कनकभूषणः भयघ्नो भव्यफलदः भक्ताभयवरप्रदः शत्रुहन्ता शमोपेतः शरणागतपोषकः साहसो सद्गुणाध्यक्षः साधुः समरदुर्जयः दुष्टदूरशिष्टपूज्यः सर्वकष्टनिवारकः दुश्चेष्टवारको दुःखभञ्जनो दुर्धरो हरिः दुःस्वप्नहन्ता दुर्धर्षः दुष्टगर्वविमोचकः भरद्वाजकुलोद्भूतः भूसुतो भव्यभूषणः रक्ताम्बरो रक्तवपुः भक्तपालनतत्परः चतुर्भुजो गदाधारी मेषवाहो मिताशनः शक्तिशूलधरः शक्तः शस्त्रविद्या विशारदः तार्किकस्तामसाधारस्तपस्वी ताम्रलोचनः तप्तकाञ्चनसङ्काशः रक्तकिञ्चल्कसन्निभः गोत्राधिदेवो गोमध्यचरो गुणविभूषणः असृगङ्गारको वक्ता देवाधीशो जनार्दनः सूर्ययाम्यप्रदेशस्थः यौवनो याम्यदिङ्मुखः त्रिकोणमण्डलगतो त्रिदशाधिपतिः सुतः शुचिः शुचिकरः शूरः शुचिवश्यः शुभावहः मेषवृश्चिकराशीशो मेधावी मितभाषिणः सुखप्रदः सुरूपाक्षः सर्वाभीष्टफलप्रदः अङ्गारकग्रहस्यैवं नाम्नामष्टोत्तरं शतम्। श्री अङ्गारक अष्टोत्तरशतनामावलिः। ॐ महीसुताय नमः। ॐ महाभागाय नमः। ॐ मङ्गलाय नमः। ॐ मङ्गलप्रदाय नमः। ॐ महावीराय नमः। ॐ महाशूराय नमः। ॐ महाबलपराक्रमाय नमः। ॐ महारौद्राय नमः। ॐ महाभद्राय नमः। ॐ माननीयाय नमः। ॐ दयाकराय नमः। ॐ मानदाय नमः। ॐ अपर्वणाय नमः। ॐ क्रूराय नमः। ॐ तापपापविवर्जिताय नमः। ॐ सुप्रतीपाय नमः। ॐ सुताम्राक्षाय नमः। ॐ सुब्रह्मण्याय नमः। ॐ सुखप्रदाय नमः। ॐ वक्रस्तम्भादिगमनाय नमः। ॐ वरेण्याय नमः। ॐ वरदाय नमः। ॐ सुखिने नमः। ॐ वीरभद्राय नमः। ॐ विरूपाक्षाय नमः। ॐ विदूरस्थाय नमः। ॐ विभावसे नमः। ॐ नक्षत्रचक्रसञ्चारिणे नमः। ॐ क्षत्रपाय नमः। ॐ क्षात्रवर्जिताय नमः। ॐ क्षयवृद्धिविनिर्मुक्ताय नमः। ॐ क्षमायुक्ताय नमः। ॐ विचक्षणाय नमः। ॐ अक्षीणफलदाय नमः। ॐ चतुर्गोचराय नमः। ॐ वीतरागाय नमः। ॐ वीतभयाय नमः। ॐ विज्वराय नमः। ॐ विश्वकारणाय नमः। ॐ नक्षत्रराशिसञ्चाराय नमः। ॐ नानाभयनिकृन्तनाय नमः। ॐ कमनीयाय नमः। ॐ दयासाराय नमः। ॐ कनत्कनकभूषणाय नमः। ॐ भयघ्नाय नमः। ॐ भव्यफलदाय नमः। ॐ भक्ताभयवरप्रदाय नमः। ॐ शत्रुहन्त्रे नमः। ॐ समुपेताय नमः। ॐ शरणागतपोषकाय नमः। ॐ साहसाय नमः। ॐ सद्गुणाध्यक्षाय नमः। ॐ साधवे नमः। ॐ समरदुर्जयाय नमः। ॐ दुष्टदूराय नमः। ॐ शिष्टपूज्याय नमः। ॐ सर्वकष्टनिवारकाय नमः। ॐ दुश्चेष्टवारकाय नमः। ॐ दुःखभञ्जनाय नमः। ॐ दुर्धराय नमः। ॐ हरये नमः। ॐ दुःखस्वप्नहन्त्रे नमः। ॐ दुर्धर्षाय नमः। ॐ दुष्टगर्वविमोचकाय नमः। ॐ भरद्वाजकुलोद्भूताय नमः। ॐ भूसुताय नमः। ॐ भव्यभूषणाय नमः। ॐ रक्ताम्बराय नमः। ॐ रक्तवपुषे नमः। ॐ भक्तपालनतत्पराय नमः। ॐ चतुर्भुजाय नमः। ॐ गदाधारिणे नमः। ॐ मेषवाहनाय नमः। ॐ अमिताशनाय नमः। ॐ मिताशनाय नमः। ॐ शक्तिशूलधराय नमः। ॐ शक्ताय नमः। ॐ शस्त्रविद्याविशारदाय नमः। ॐ तार्किकाय नमः। ॐ तापसाधाराय नमः। ॐ तपस्विने नमः। ॐ ताम्रलोचनाय नमः। ॐ तप्तकाञ्चनसङ्काशाय नमः। ॐ रक्तकिञ्जल्कसन्निभाय नमः। ॐ गोत्राधिदेवताय नमः। ॐ गोमध्यचराय नमः। ॐ गुणविभूषणाय नमः। ॐ असृजे नमः। ॐ अङ्गारकाय नमः। ॐ वक्त्रे नमः। ॐ देवाधीशाय नमः। ॐ जनार्दनाय नमः। ॐ सूर्ययाम्यप्रदेशस्थाय नमः। ॐ यौवनाय नमः। ॐ याम्यदिङ्मुखाय नमः। ॐ त्रिकोणमण्डलगताय नमः। ॐ त्रिदशाधिपसन्नुताय नमः। ॐ शुचये नमः। ॐ शुचिकराय नमः। ॐ शूराय नमः। ॐ शुचिवश्याय नमः। ॐ शुभावहाय नमः। ॐ मेषवृश्चिकराशीषाय नमः। ॐ मेधाविने नमः। ॐ मितभाषिणे नमः। ॐ सुखप्रदाय नमः। ॐ सुरूपाक्षाय नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। ॐ श्रीमते अङ्गारकाय नमः। इति अङ्गारक अष्टोत्तरशतनामावलिः सम्पूर्णम्। अङ्गारकाष्टोत्तरशतनामस्तोत्रम्। महीसुतो महाभागः मङ्गलो मङ्गलप्रदः महावीरो महाशूरः महाबलपराक्रमः महारौद्रो महाभद्रमाननीयो दयाकरः मानदो पर्वणः क्रूरः तापपापविवर्जितः सुप्रतीपः सुताम्राक्षः सुब्रह्मण्यो सुखप्रदः वक्रस्तम्भादिगमनः वरेण्यो वरदः सुखी वीरभद्रो विरूपाक्षः विदूरस्थो विभावसुः नक्षत्रचक्रसञ्चारी क्षत्रपोक्षात्रवर्जितः क्षयवृद्धिविनिर्मुक्तः क्षमायुक्तो विचक्षणः अक्षीणफलदश्चैव चतुर्गोचर एव च वीतरागो वीतभयः विज्वरो विश्वकारणः नक्षत्रराशिसञ्चारः नानाभयनिकृन्तनः कमनीयो दयासारः कनत्कनकभूषणः भयघ्नो भव्यफलदः भक्ताभयवरप्रदः शत्रुहन्ता शमोपेतः शरणागतपोषकः साहसो सद्गुणाध्यक्षः साधुः समरदुर्जयः दुष्टदूरशिष्टपूज्यः सर्वकष्टनिवारकः दुश्चेष्टवारको दुःखभञ्जनो दुर्धरो हरिः दुःस्वप्नहन्ता दुर्धर्षः दुष्टगर्भविमोचकः भरद्वाजकुलोद्भूतः भूसुतो भव्यभूषणः रक्ताम्बरो रक्तवपुः भक्तपालनतत्परः चतुर्भुजो गदाधारी मेषवाहो मिताशनः शक्तिशूलधरः शक्तः शस्त्रविद्या विशारदः तार्किकस्तामसाधारस्तपस्वी ताम्रलोचनः तप्तकाञ्चनसङ्काशः रक्तकिञ्चल्कसन्निभः गोत्राधिदेवो गोमध्यचरो गुणविभूषणः असृगङ्गारको वक्ता देवाधीशो जनार्दनः सूर्ययाम्यप्रदेशस्थः यौवनो याम्यदिङ्मुखः त्रिकोणमण्डलगतो त्रिदशाधिपतिः सुतः शुचिः शुचिकरः शूरः शुचिवश्यः शुभावहः मेषवृश्चिकराशीशो मेधावी मितभाषिणः सुखप्रदः सुरूपाक्षः सर्वाभीष्टफलप्रदः अङ्गारकग्रहस्यैवं नाम्नामष्टोत्तरं शतम्। श्री अङ्गारक अष्टोत्तरशतनामावलिः। ॐ महीसुताय नमः। ॐ महाभागाय नमः। ॐ मङ्गलाय नमः। ॐ मङ्गलप्रदाय नमः। ॐ महावीराय नमः। ॐ महाशूराय नमः। ॐ महाबलपराक्रमाय नमः। ॐ महारौद्राय नमः। ॐ महाभद्राय नमः। ॐ माननीयाय नमः। ॐ दयाकराय नमः। ॐ मानदाय नमः। ॐ अपर्वणाय नमः। ॐ क्रूराय नमः। ॐ तापपापविवर्जिताय नमः। ॐ सुप्रतीपाय नमः। ॐ सुताम्राक्षाय नमः। ॐ सुब्रह्मण्याय नमः। ॐ सुखप्रदाय नमः। ॐ वक्रस्तम्भादिगमनाय नमः। ॐ वरेण्याय नमः। ॐ वरदाय नमः। ॐ सुखिने नमः। ॐ वीरभद्राय नमः। ॐ विरूपाक्षाय नमः। ॐ विदूरस्थाय नमः। ॐ विभावसे नमः। ॐ नक्षत्रचक्रसञ्चारिणे नमः। ॐ क्षत्रपाय नमः। ॐ क्षात्रवर्जिताय नमः। ॐ क्षयवृद्धिविनिर्मुक्ताय नमः। ॐ क्षमायुक्ताय नमः। ॐ विचक्षणाय नमः। ॐ अक्षीणफलदाय नमः। ॐ चतुर्गोचराय नमः। ॐ वीतरागाय नमः। ॐ वीतभयाय नमः। ॐ विज्वराय नमः। ॐ विश्वकारणाय नमः। ॐ नक्षत्रराशिसञ्चाराय नमः। ॐ नानाभयनिकृन्तनाय नमः। ॐ कमनीयाय नमः। ॐ दयासाराय नमः। ॐ कनत्कनकभूषणाय नमः। ॐ भयघ्नाय नमः। ॐ भव्यफलदाय नमः। ॐ भक्ताभयवरप्रदाय नमः। ॐ शत्रुहन्त्रे नमः। ॐ समुपेताय नमः। ॐ शरणागतपोषकाय नमः। ॐ साहसाय नमः। ॐ सद्गुणाध्यक्षाय नमः। ॐ साधवे नमः। ॐ समरदुर्जयाय नमः। ॐ दुष्टदूराय नमः। ॐ शिष्टपूज्याय नमः। ॐ सर्वकष्टनिवारकाय नमः। ॐ दुश्चेष्टवारकाय नमः। ॐ दुःखभञ्जनाय नमः। ॐ दुर्धराय नमः। ॐ हरये नमः। ॐ दुःखस्वप्नहन्त्रे नमः। ॐ दुर्धर्षाय नमः। ॐ दुष्टगर्वविमोचकाय नमः। ॐ भरद्वाजकुलोद्भूताय नमः। ॐ भूसुताय नमः। ॐ भव्यभूषणाय नमः। ॐ रक्ताम्बराय नमः। ॐ रक्तवपुषे नमः। ॐ भक्तपालनतत्पराय नमः। ॐ चतुर्भुजाय नमः। ॐ गदाधारिणे नमः। ॐ मेषवाहनाय नमः। ॐ अमिताशनाय नमः। ॐ मिताशनाय नमः। ॐ शक्तिशूलधराय नमः। ॐ शक्ताय नमः। ॐ शस्त्रविद्याविशारदाय नमः। ॐ तार्किकाय नमः। ॐ तापसाधाराय नमः। ॐ तपस्विने नमः। ॐ ताम्रलोचनाय नमः। ॐ तप्तकाञ्चनसङ्काशाय नमः। ॐ रक्तकिञ्जल्कसन्निभाय नमः। ॐ गोत्राधिदेवताय नमः। ॐ गोमध्यचराय नमः। ॐ गुणविभूषणाय नमः। ॐ असृजे नमः। ॐ अङ्गारकाय नमः। ॐ वक्त्रे नमः। ॐ देवाधीशाय नमः। ॐ जनार्दनाय नमः। ॐ सूर्ययाम्यप्रदेशस्थाय नमः। ॐ यौवनाय नमः। ॐ याम्यदिङ्मुखाय नमः। ॐ त्रिकोणमण्डलगताय नमः। ॐ त्रिदशाधिपसन्नुताय नमः। ॐ शुचये नमः। ॐ शुचिकराय नमः। ॐ शूराय नमः। ॐ शुचिवश्याय नमः। ॐ शुभावहाय नमः। ॐ मेषवृश्चिकराशीशाय नमः। ॐ मेधाविने नमः। ॐ मितभाषिणे नमः। ॐ सुखप्रदाय नमः। ॐ सुरूपाक्षाय नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। ॐ श्रीमते अङ्गारकाय नमः। इति अङ्गारक अष्टोत्तरशतनामावलिः सम्पूर्णम्। अङ्गारकाष्टोत्तरशतनामस्तोत्रम्। महीसुतो महाभागः मङ्गलो मङ्गलप्रदः महावीरो महाशूरः महाबलपराक्रमः महारौद्रो महाभद्रमाननीयो दयाकरः मानदो पर्वणः क्रूरः तापपापविवर्जितः सुप्रतीपः सुताम्राक्षः सुब्रह्मण्यो सुखप्रदः वक्रस्तम्भादिगमनः वरेण्यो वरदः सुखी वीरभद्रो विरूपाक्षः विदूरस्थो विभावसुः नक्षत्रचक्रसञ्चारी क्षत्रपो क्षात्रवर्जितः क्षयवृद्धिविनिर्मुक्तः क्षमायुक्तो विचक्षणः अक्षीणफलदश्चैव चतुर्गोचर एव च वीतरागो वीतभयः विज्वरो विश्वकारणः नक्षत्रराशिसञ्चारः नानाभयनिकृन्तनः कमनीयो दयासारः कनत्कनकभूषणः भयघ्नो भव्यफलदः भक्ताभयवरप्रदः शत्रुहन्ता शमोपेतः शरणागतपोषकः साहसो सद्गुणाध्यक्षः साधुः समरदुर्जयः दुष्टदूरशिष्टपूज्यः सर्वकष्टनिवारकः दुश्चेष्टवारको दुःखभञ्जनो दुर्धरो हरिः दुःस्वप्नहन्ता दुर्धर्षः दुष्टगर्वविमोचकः भरद्वाजकुलोद्भूतः भूसुतो भव्यभूषणः रक्ताम्बरो रक्तवपुः भक्तपालनतत्परः चतुर्भुजो गदाधारी मेषवाहो मिताशनः शक्तिशूलधरः शक्तः शस्त्रविद्या विशारदः तार्किकस्तामसाधारस्तपस्वी ताम्रलोचनः तप्तकाञ्चनसङ्काशः रक्तकिञ्चल्कसन्निभः गोत्राधिदेवो गोमध्यचरो गुणविभूषणः असृगङ्गारको वक्ता देवाधीशो जनार्दनः सूर्ययाम्यप्रदेशस्थः यौवनो याम्यदिङ्मुखः त्रिकोणमण्डलगतो त्रिदशाधिपतिः सुतः शुचिः शुचिकरः शूरः शुचिवश्यः शुभावहः मेषवृश्चिकराशीशो मेधावी मितभाषिणः सुखप्रदः सुरूपाक्षः सर्वाभीष्टफलप्रदः अङ्गारकग्रहस्यैवं नाम्नामष्टोत्तरं शतम्।